श्री आदित्यहृदय स्तोत्रम् विनियोगः। ओम अस्य श्री आदित्यहृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः। आदित्यहृदये भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभाविनः एष देवासुरगणा लोकान् पातिगवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणं ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुहुसामपारगः कनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगदपतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा तारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमद्य गतो वचस्त्वरेति। श्री आदित्य कवचम्
ओम अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतीच्छन्दसि गृणिरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं गृहेश्च परिवेष्टितं ध्यायन् स्तवन् पठन्नाम यः सूर्यकवचं सदा गृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगदपते अयातयामं तं किञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्री आदित्यहर्षणस्तोत्रम्। वैष्णवानां हरिस्त्वं शिवस्त्वं स्वयं शक्तिरूपस्त्वमेवानयस्त्वं नतिः त्वं गणाधिकृतस्त्वं सुरेशाधिपस्त्वं मरुत्वान्द्रविस्त्वं सदा स्तोचतां त्वं सदा लोककल्याणकृन्मण्डलः तप्यमानो जगद्भूतिसिद्धै नभे रातिरात्रे निवष्टा भवग्निं तथा द्वादशात्मन् सदानन्दमग्नो भव। जन्ममात्रेण चासक्तिग्रस्तो वयं शाम्बरीबन्धने विस्मृताश्चार्थिनः भक्तिभावेन हीनाय जोषालयोर्कादितेयोष्णरश्मे प्रसन्नो मयि अकृतार्थाय ब्रह्माण्डसाधस्तथा तायको विष्णुरूपेण कल्पान्तरे यो महान्ते शिवश्चण्डनीलो नटो दक्षजाङ्गप्रभस्त्वं सदा रोचतां ब्राह्मणो बाहुजोन्याश्च वर्णाश्रमा ब्रह्मचर्याद्यतित्वो ऋषिके ध्रुवः कर्मकामादिरूपेण चावस्थितः प्राणतत्त्वो महेन्द्रः प्रसन्नोऽवतु अस्मदाचार्य प्रोक्तं प्रमाणं परं याचकाः पादपद्मानुकम्प्यास्तव स्वस्य जन्मान्तराचक्रमुक्तास्तदा नरः जीवस्तुरिच्छामि धामं कथं शौचमाचारमस्मत् प्रमुक्तः कृतः स्वात्मधर्माद्विमुक्तास्तु पापे रतः केवलं कुक्षिपूर्वेर्वयं याजका हे धमोद्धारणस्त्रीप्त
तप्यतात्तापनः पूजितोदस्रतातान्वयायेस्तथा ऋग्यजुर्वेदसामं चतुर्थो यथा आगमः पञ्चकाले क्रमे वेदकस्त्वं विहङ्गः सदानन्दितोऽस्मासु हि सप्तलोकार्णवाश्चान्तरीपः स्वरा योगिनो रश्मयः सप्तधारोपितः औषधे छन्दभावेन्न गोमारुतेः पालकादित्यसंज्ञापतेरोचताम् कौशलेन्द्रकृतस्योष्णरश्म्यर्पितस्याग्रतः सूर्यवर्णस्य उत्कूर्जकः हर्षितो वाद्ययन्त्रादिभिर्भूषितोऽत्यहार्यं गतिं सूर्यतत्त्वां परां विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभाविनः एष देवासुरगणा लोकान् पातिगवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या यश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणं ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुहुसामपारगः कनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषुपरिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव
पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा तारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदन् निरीक्ष्य रामम् मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयम् विदित्वा सुरगणमद्य गतो वचस्त्वरेति। श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतीच्छन्दसि गृणिरीति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यम् गृहेश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा गृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ओरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तु शाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगदपते अयातयामं तं किञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्री आदित्यहर्षण स्तोत्रम्। वैष्णवानां हरिस्त्वं शिवस्त्वं स्वयं शक्तिरूपस्त्वमेवानयस्त्वं नतिः त्वं गणाधिकृतस्त्वं सुरेशाधिपस्त्वं मरुत्वान्द्रविस्त्वं सदा स्तोचताम् त्वं सदा लोककल्याणकृन्मण्डलः तप्यमानो जगद्भूतिसिद्धै नभे रातिरात्रे निवष्टा भवग्निं तथा द्वादशात्मन् सदानन्दमग्नो भव। जन्ममात्रेण चासक्तिग्रस्तो वयं शाम्बरीबन्धने विस्मृताश्चार्थिनः भक्तिभावेन हीनाय जोषालयोर्कादितेयोष्णरश्मे प्रसन्नो मयि अकृतार्थाय ब्रह्माण्डसाधस्तथा तायको विष्णुरूपेण कल्पान्तरे यो महान्ते शिवश्चण्डनीलो नटो दक्षजाङ्गप्रभस्त्वं सदा रोचताम् ब्राह्मणो बाहुजोन्याश्च वर्णाश्रमा ब्रह्मचर्याद्यतित्वं
दृष्टो ऋषिके ध्रुवः धर्मकामादिरूपेण चावस्थितः प्राणतत्त्वो महेन्द्रः प्रसन्नोऽवतु अस्मदाचार्य प्रोक्तं प्रमाणं परं याचकाः पादपद्मानुकम्प्यास्तव स्वस्य जन्मान्तराचक्रमुक्तास्तदा नरः जीवस्तुरिच्छामि धामं कथं शौचमाचारमस्मत् प्रमुक्तः कृतः स्वात्मधर्माद्विमुक्तास्तु पापे रतः केवलं कुक्षिपूर्वेर्वयं याजका हेधमोद्धारणस्त्रेप्यतात्तापनः पूजितोदस्रतातान्वयायेस्तथा ऋग्यजुर्वेदसामं चतुर्थो यथा आगमः पञ्चकाले क्रमे वेदकस्त्वं विहङ्गः सदानन्दितोऽस्मासु हि सप्तलोकार्णवाश्चान्तरीपः स्वरा योगिनो रश्मयः सप्तधारोपितः औषधे छन्दभावेन्न गोमारुतेः पालकादित्यसंज्ञापतेरोचताम् कौशलेन्द्रकृतस्योष्णरश्म्यर्पितस्याग्रतः सूर्यवर्णस्य उत्कूर्जकः हर्षितो वाद्ययन्त्रादिभिर्भूषितोऽत्यहार्यं गतिं सूर्यतत्त्वां परां विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप छन्दः आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभाविनः एष देवासुरगणा लोकान् पातिगवस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणं ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुहुसामपारगः कनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय
ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा तारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परम हर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमद्य गतो वचस्त्वरेति श्री आदित्य कवचम् ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतीच्छन्दसि गृणिरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यम् गृहेश्च परिवेष्टितम् ध्यायन् पठन्नाम यः सूर्यकवचम् सदा गृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ओरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तु शाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगदपते अयातयामं तं किञ्चिद वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात् श्री आदित्यहर्षणस्तोत्रम् वैष्णवानां हरिस्त्वं शिवस्त्वं स्वयं शक्तिरूपस्त्वमेवानयस्त्वं नतिः त्वं गणाधिकृतस्त्वं सुरेशाधिपस्त्वं मरुत्वान्द्रविस्त्वं सदा स्तोचतां त्वं सदा लोककल्याणकृन्मण्डलः तप्यमानो जगद्भूतिसिद्धै नभे रातिरात्रे निवष्टा भवग्निं तथा
द्वादशात्मन् सदानन्दमग्नो भव। जन्ममात्रेण चासक्तिग्रस्तो वयं शाम्बरी बन्धने विस्मृताश्चार्थिनः। भक्तिभावेन हीनाय जोषालयोर्कादितेयोष्णरश्मे प्रसन्नो मयि। अकृतार्थाय ब्रह्माण्डसाधस्तथा तायको विष्णुरूपेण कल्पान्तरे। यो महान्ते शिवश्चण्डनीलो नटो दक्षजाङ्गप्रभस्त्वं सदा रोचताम्। ब्राह्मणो बाहुजोन्याश्च वर्णाश्रमा ब्रह्मचर्याद्यतित्वो ऋषिके ध्रुवः। कर्मकामादिरूपेण चावस्थितः प्राणतत्त्वो महेन्द्रः प्रसन्नोऽवतु। अस्मदाचार्यप्रोक्तं प्रमाणं परं याचकाः पादपद्मानुकम्प्यास्तव। स्वस्य जन्मान्तराचक्रमुक्तास्तदा नरः जीवस्तुरिच्छामि धामं कथम्। शौचमाचारमस्मत् प्रमुक्तः कृतः स्वात्मधर्माद्विमुक्तास्तु पापे रतः। केवलं कुक्षिपूर्वेर्वयं याजका हेधमोद्धारणस्त्रेप्यतात्तापनः। पूजितोदस्रतान्वयायेस्तथा ऋग्यजुर्वेदसामं चतुर्थो यथा। आगमः पञ्चकाले क्रमे वेदकस्त्वं विहङ्गः सदानन्दितोऽस्मासु हि। सप्तलोकार्णवाश्चान्तरीपः स्वरा योगिनो रश्मयः सप्तधारोपितः। औषधे छन्दभावेन्न गोमारुतेः पालकादित्यसंज्ञापतेरोचताम्। कौशलेन्द्रकृतस्योष्णरश्म्यर्पितस्याग्रतः सूर्यवर्णस्य उत्कूर्जकः। हर्षितो वाद्ययन्त्रादिभिर्भूषितोऽत्यहार्यं गतिं सूर्यतत्त्वां पराम्। विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः। आदित्य हृदय भूतो भगवान् ब्रह्मा देवता निरस्ताशेष विघ्नतया ब्रह्म विद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभाविनः। एष देवासुरगणा लोकान् पातिगवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः। पितरो वसवः साध्या यश्विनौ मरुतो मनुः। वायुर्वह्निः प्रजाप्राणं ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः। अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुहुसामपारगः। कनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः। आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः।
तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगदपतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा तारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमद्य गतो वचस्त्वरेति श्री आदित्य कवचम् ओम अस्य श्रीमदादित्यकवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतीच्छन्दसि गृणिरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यं गृहेश्च परिवेष्टितं ध्यायन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगदपते अयातयामं तं किञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं
यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री आदित्यहर्षण स्तोत्रम्। वैष्णवानां हरिस्त्वं शिवस्त्वं स्वयं शक्तिरूपस्त्वमेवानयस्त्वं नतिः। त्वं गणाधिकृतस्त्वं सुरेशाधिपस्त्वं मरुत्वान्द्रविस्त्वं सदा स्तोचताम्। त्वं सदा लोककल्याणकृन्मण्डलः तप्यमानो जगद्भूतिसिद्धै नभे। रातिरात्रे निवष्टा भवग्निं तथा द्वादशात्मन् सदानन्दमग्नो भव। जन्ममात्रेण चासक्तिग्रस्तो वयं शाम्बरीबन्धने विस्मृताश्चार्थिनः। भक्तिभावेन हीनाय जोषालयोर्कादितेयोष्णरश्मे प्रसन्नो मयि। अकृतार्थाय ब्रह्माण्डसाधस्तथा तायको विष्णुरूपेण कल्पान्तरे। यो महान्ते शिवश्चण्डनीलो नटो दक्षजाङ्गप्रभस्त्वं सदा रोचताम्। ब्राह्मणो बाहुजोन्याश्च वर्णाश्रमा ब्रह्मचर्याद्यतित्वो ऋषिके ध्रुवः। कर्मकामादिरूपेण चावस्थितः प्राणतत्त्वो महेन्द्रः प्रसन्नोऽवतु। अस्मदाचार्य प्रोक्तं प्रमाणं परं याचकाः पादपद्मानुकम्प्यास्तव। स्वस्य जन्मान्तराचक्रमुक्तास्तदा नरः जीवस्तुरिच्छामि धामं कथम्। शौचमाचारमस्मत् प्रमुक्तः कृतः स्वात्मधर्माद्विमुक्तास्तु पापे रतः। केवलं कुक्षिपूर्वेर्वयं याजका हेधमोद्धारणस्त्रेप्यतात्तापनः। पूजितोदस्रतान्वयायेस्तथा ऋग्यजुर्वेदसामं चतुर्थो यथा। आगमः पञ्चकाले क्रमे वेदकस्त्वं विहङ्गः सदानन्दितोऽस्मासु हि। सप्तलोकार्णवाश्चान्तरीपः स्वरा योगिनो रश्मयः सप्तधारोपितः। औषधे छन्दभावेन्न गोमारुतेः पालकादित्यसंज्ञापतेरोचताम्। कौशलेन्द्रकृतस्योष्णरश्म्यर्पितस्याग्रतः सूर्यवर्णस्य उत्कूर्जकः। हर्षितो वाद्ययन्त्रादिभिर्भूषितोऽत्यहार्यं गतिं सूर्यतत्त्वां पराम्। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः। आदित्यहृदये भूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभाविनः। एष देवासुरगणा लोकान् पातिगवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः। पितरो वसवः साध्या यश्विनौ मरुतो मनुः। वायुर्वह्निः प्रजाप्राणं ऋतुकर्ता प्रभाकरः।
आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुहुसामपारगः कनवृष्टिरपां मित्रो विन्द्यवीति प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा तारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिडाचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमद्य गतो वचस्त्वरेति श्री आदित्यकवचम् ओम अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतीच्छन्दसि गृणिरीति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरैः सदा वन्द्यम् गृहेश्च परिवेष्टितम् ध्यायन् स्तवन् पठन्नाम यः सूर्यकवचम् सदा गृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु तुषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन्नारायण जगदपते अयातयामं तं किञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय
दण्डवत प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्री आदित्यहर्षणस्तोत्रम्। वैष्णवानां हरिस्त्वं शिवस्त्वं स्वयं शक्तिरूपस्त्वमेवानयस्त्वं नतिः त्वं गणाधिकृतस्त्वं सुरेशाधिपस्त्वं मरुत्वान्द्रविस्त्वं सदा स्तोचतां त्वं सदा लोककल्याणकृन्मण्डलः तप्यमानो जगद्भूतिसिद्धै नभे रातिरात्रे निवष्टा भवग्निं तथा द्वादशात्मन् सदानन्दमग्नो भव। जन्ममात्रेण चासक्तिग्रस्तो वयं शाम्बरीबन्धने विस्मृताश्चार्थिनः भक्तिभावेन हीनाय जोषालयोर्कादितेयोष्णरश्मे प्रसन्नो मयि अकृतार्थाय ब्रह्माण्डसाधस्तथा तायको विष्णुरूपेण कल्पान्तरे यो महान्ते शिवश्चण्डनीलो नटो दक्षजाङ्गप्रभस्त्वं सदा रोचतां ब्राह्मणो बाहुजोन्याश्च वर्णाश्रमा ब्रह्मचर्याद्यतित्वो ऋषिके ध्रुवः धर्मकामादिरूपेण चावस्थितः प्राणतत्त्वो महेन्द्रः प्रसन्नोऽवतु अस्मदाचार्य प्रोक्तं प्रमाणं परं याचकाः पादपद्मानुकम्प्यास्तव स्वस्य जन्मान्तराचक्रमुक्तास्तदा नरः जीवस्तुरिच्छामि धामं कथं शौचमाचारमस्मत् प्रमुक्तः कृतः स्वात्मधर्माद्विमुक्तास्तु पापे रतः केवलं कुक्षिपूर्वेर्वयं याजका हेधमोद्धारणस्त्रेप्यतात्तापनः पूजितोदस्रतातान्वयायेस्तथा ऋग्यजुर्वेदसामं चतुर्थो यथा आगमः पञ्चकाले क्रमे वेदकस्त्वं विहङ्गः सदानन्दितोऽस्मासु हि सप्तलोकार्णवाश्चान्तरीपः स्वरा योगिनो रश्मयः सप्तधारोपितः औषधे छन्दभावेन्न गोमारुतेः पालकादित्यसंज्ञापतेरोचताम् कौशलेन्द्रकृतस्योष्णरश्म्यर्पितस्याग्रतः सूर्यवर्णस्य उत्कूजकः हर्षितो वाद्ययन्त्रादिभिर्भूषितोऽत्यहार्यं गतिं सूर्यतत्त्वां पराम्।